कथां वा कां कथाम् इति बालः अभियुजे वृद्धं। काञ्चन कथां, यदि कथामेकां वदसि तर्हि अहम् अनुदिवसं ते 50 रूप्यकाणि दास्यामि इति सुब्रह्मण्यशास्त्री पुनः नारिकेलवृक्षस्य ऊर्ध्वभागान् प्रेक्षमाणः उदासीनतया 50 रूप्यकाणि तस्य 5 रूप्यकाणि इव स्वल्पता प्रकाशकवाचा सः प्रत्युवाच। ततः किञ्चित् विचिन्त्य बालकः तत्र भूमौ क्रीडन्तं कुक्कुरशावकं प्रेक्ष्य मस्तके कथाकः कथामेकां वक्तुं प्रारभत। पूर्वं शिलाकुटीरम् इत्याख्यो ग्रामः एकः आसीत्। तत्र सर्वे जनाः निर्धनिनः धनिनश्च शिलाभिर्निर्मितेषु एव कुटीरेषु अवसन्। ते सर्वेपि तत्र भूमिजप्रियाः अर्थात् वृक्षप्रियाः। तत्र ग्रामारूढान् वृक्षान् स्वबान्धवान् इव भावयन्तस्ते वृक्षान् छित्त्वा तदुपयुज्य गृहं निर्मातुं नाभिलषन्। सः ग्रामः एकस्मिन् गिरिप्रदेशे आसीत्। अतः शिलानां पाषाणानां च उपलब्धिस्तत्र सुलभा अपि आसीत्। इति कृत्वा सुलभतया ते प्रस्तरैः स्वसदनानि निर्ममिरे। तत्र एकः दुष्टः पुरुषः आसीत्। तस्य वज्रबाहुः इति नाम दत्तं। सः आबाल्यात् मल्लयुद्धे कृताभ्यासः वपुषा महान् अवर्तत, किन्तु मनसि किञ्चिन् मूढः। मार्गे ये जनाः तत्पुरतः आक्रामन्ति तान् सर्वान् सः अपीडयत्। नराश्चेत् तदुपान्तिकं गत्वा पृष्ठतः तेषां शिरसि सः मन्दमताडयत्। किन्तु तस्य मन्दताडनमेव वज्रताडनमिव आसीत् तेषां, यतः तस्य अन्वर्थनाम्नः सदृशं सः वज्रबाहुरासीत्। अतः
वज्रबाहौ मार्गे स्थिते न केऽपि तत्र जिगमिषन्ति तन्मार्गे। यदि तत्र स्त्रियः प्रयान्ति मार्गे, सः तासां हेलाम् अकरोत्, मां मम भार्या भव, मम भार्याभावं स्वीकुरु, लौकिकपरलौकिकसुखानि च अहं तुभ्यं प्रदर्शयामि इत्येवं सः ग्राम्यतया ताः स्त्रियः सह पर्यहासयत्। गृहे तस्य पितरौ यद्यपि कृशवपुष्कौ, विशिष्य पुत्रस्य समीपे स्थितयोः अतिकृशभावापन्नयोः सत्योः अपि तौ पितरौ पुत्रं सर्वदा सन्मार्गे प्रवेशयितुं प्रयतमानौ आस्ताम्। अतः सर्वदा किमपि कारणम् उद्दिश्य तं व्यनिन्दयताम्। बाल्यादेव सः अतीव बलिष्ठः इति कृत्वा मनसि निष्करुणः सर्वान् हिनस्ति, परपीडासक्तः अयम् इति कृत्वा न केऽपि तत्र स्नेहम् अवाञ्छन्। अतः यद्यपि परेषां विषये तस्य ईशित्वं किमप्यासीत्, तथापि तस्य जीवने साहाय्यं दातुं सुहृद् न कोऽप्यासीत्। अतः अयं वराकः सर्वदा एकाकी परबाधनसमयाभावे, परबाधनवृत्त्याभावे, तस्य बाधापात्राभावे, तद्बाधितपात्राभावे सः क्वचित् वृक्षस्य अधः, क्वचित् कानने वा एकाकी तिष्ठन् मनसो मार्गे स्वेच्छतया कयाचन शुचा सह प्रयतन् यीयासुरासीत्, प्रयीयासुरासीत्। यथा परबालकाः स्वोचितां नारीमन्विष्य तं परिणीय सुखिनो वर्तन्ते, तथापि भवितुं मनया अनेन न शक्यत, यतो ह्ययम् अतीव महादेही। अमुं प्रेक्ष्यैव सर्वाः स्त्रियः भयाविष्टाः, भयाकृष्टाः आसन् इति कृत्वा प्रेम्णो विषयेऽपि अस्य दौर्भाग्यमेवासीत्। सः जीविकायै किमपि कर्तव्यम् इति विनिश्चित्य एकदा तत्र शिलाकुटीरग्रामे धनिकानां गृहनिर्माणाय ये दैनन्दिनवृत्तिकराणाम् औघाः
काननात् गिरिभ्यश्च शिलाः आनयन्तः आसन्। तेष्वेकस्मिन् भागं वोढुम् अयं न्यश्चिन्वत्। निश्चयामास। अनेके सेवकाधिपतयः दैनन्दिन कर्मकरनेतारः अमुं स्वसङ्घे नियोजयितुं वाञ्छुका आसन्, परन्तु अयं स्वेच्छतया एकत्र सरलजनानां निर्मिते सङ्घे आत्मानं नियोजयामास। एकदा स्वसङ्घस्थैः जनैः सह एकस्य धनिनः गृहनिर्माणाय अगात्। तत्र महान् प्रदेशः परितः पैन् इति आङ्ग्लभाषायाम् उच्यमानस्य वृक्षस्य जात्या परितः सुरभितस्तत्प्रदेशः। तत्र अनेकविधपक्षिणः वृक्षाश्रयिणाः आसन्, वृक्षम् आश्रिताः आसन्। अतः सन्ततं तत्प्रदेशे पक्षिणां कूजनश्रुतिः साध्या भवत् इति कृत्वा क्रूरोऽप्ययं तस्मिन् प्रदेशे काञ्चन पूर्वाननुभूतां शान्तिं लेभे। अतः अवर्तमानेन केनचन शान्तचित्तत्वेन सह वृत्त्याम् आत्मानं प्रावेशयत्। शान्त्या जिजीविषा तदानीमेव प्रप्रथमं समुदिता तन्मनसि। अतः सन्तोषेण स्वसहकर्मकरैः सरलनरैश्च सह वृत्तिम् अकार्षीत्। एकदा उग्रतया कर्तृषु तेषु सत्सु तत्र एकः मात्रा त्यक्तः शुनश्शावकस्तत्र आयात्। प्रप्रथमं तत्र कर्मकराणां सामीप्यम् आगन्तुं भीतः सः, तथापि आश्रयम् अपेक्षमाणः लघुशिशुः किञ्चित् पुरस्सृत्य सहसा भियाकृष्टः पुनः निवार्य ततः पुनः किञ्चित् जनानां समीपं गन्तुं प्रयत्य पुनः तेषां महतीं मूर्तिं प्रेक्ष्य शङ्कमानः क्वचित् गत्वा आत्मानम् आच्छाद्य पुनः शनैः तस्मात् स्थलात् बहिरागम्य पुनः दूरीकृत्य आत्मानम् इत्येवं सः तत्र डोलायमानः आसीत् शिशुः। परन्तु सायङ्काले यदा एते
कर्मकराः स्ववृत्तिं समाप्य किञ्चित् भोजनाय एकत्र अग्निं निर्माय तत्परितः उपाविशन्। तदानीम् अयमपि शिशुः, शुनः शिशुः बुभुक्षया तीव्रया प्रहृतः। तद् तत् अदूरितेन आक्रमणेन निःशब्दं तेषां नैकट्यं प्राप्य लाङ्गूलम् अचालयत्। तद्दृष्ट्वा वज्रबाहुः शनैः स्वहस्तेन भूम्नस्तं शिशुम् आदाय स्वाङ्गे वज्रबाहुः निज भवतु। सः हस्तेनैकेन तं धावनात् निगृह्य स्थिरतया तं गृह्णन् स्वस्थालिकायाः तस्मै किञ्चित् भोज्यवस्तु अखादयत्, तेन अखादयत्, अधिखादयोर्। सोऽपि शिशुः कुतूहलेन अभुनक्तं तद्। इत्येवं द्वाभ्यां दिनाभ्यां तत्र आगम्य तत्परिवारस्य वृत्तिकारपरिवारस्य मध्ये सोऽपि शिशुस्तत्रोपविशन् तेषां भोज्यवस्तुनः एकं लघुभागं तेन पृथक् कृतं अभुञ्जत्, अभुनक्। ततः केभ्यश्चन दिनेभ्यः केषुचन दिनेषु गतेषु तद्वृत्तिः समाप्ता अभवत्। तद् हर्म्योऽपि अतिविशालः, अतिगम्भीरः, मार्गयात्रिणां दर्शनाकर्षकः इव निर्मितः आसीत्। तद् गृहस्थानां प्रीतिश्च सम्पादिता अनेन वज्रबाह्वादि वृत्तिकरौघेन। यदा वज्रबाहुः वृत्त्यनन्तरं स्वगृहं प्रति प्रतस्थे, तदानीं क्वचित्
सः शुनशिशुः उत्प्लुत्योत्प्लुत्योत्प्लुत्य तस्य चरणनिकटम् आगत्य तत्परितः अधावत् कुतूहली। तद्दर्शने एव वज्रबाहोः मनसि करुणावृष्टिः अवर्षयत्। तदनन्तरं सः सम्पूर्णतया नवीनः पुरुषः, सम्पूर्णतया सः परिवर्तितः अजायत। पूर्वं न कैश्चन सः वाञ्छितः, न केऽपि तेन आत्मानं समबन्धयत्। स्वपितरावेव सदा तं निरभर्त्स्यताम्। नारीणाम् अस्य प्रेक्षणमात्रे एव जुगुप्सा एव अजायत। तादृग् महच्छोकावस्थास्थोऽयं पूर्वं स्वमहता वपुषा अन्यान् बाधमानः, तेषां प्रतिकृत्या तदपेक्षया अधिकतया बाधितः। इदानीम् अस्य अवर्णभाषिणा मृगेण शिशुना इदानीं करुणाख्यं रसम् अन्वभूत्। इति कथाम् आकर्ण्य सः वृद्धः स्मितालङ्कृताननः अमुं बालकं सम्यक् प्रसरति कल्पना ते। एतत् गृह्यतां 50 रूप्यकाणि इति स्ववस्त्रात् उद्धृत्य तस्मै प्रादात्। श्वः आगम्य अपरां कथां ब्रूहि इति तं प्रोवाच। सोऽपि हृष्टो बालकः गृहं प्रति प्रत्यगात्।